त्रिनवतितमं दशकं 93 गुरुशिक्षावर्णनम्। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्मात् पुरुष इह वरः तज्जनिर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुः लोकवृत्ते विभूमन् सर्वाक्रान्तापि भूमिः न हि चलति ततः सत्क्षमां शिक्षयेयम् गृह्णीयामीश तत्तद्विषयपरिचरेऽपि अप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुर उदकवत् वह्नि वन्मास्म गृह्णां सर्वाणीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयां पुष्टिर्नष्टिः कलानां शशिन इव तनोः नात्मनोऽस्तीति विद्यां तोयादिव्यस्तमार्ताण्डवत् अपि च धनुष्वेकतां त्वत्प्रसादात् स्नेहात् व्याधास्त पुत्र प्रणयमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नन् सहेय क्षुधमपि शयुवत् सिन्धुवत् श्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वत् धनचयनवशात् माहमीश प्रणेशम् मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघं हर्तान्यस्तं हि माध्वीहर इव मृगवन्मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये झष इव बडिशे पिङ्गलावन्निराशः सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्न हन्यै वर्तेयत्यक्तमानः सुखमतिशिशुवत् निस्सहायश्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृतिव क्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेषु अहिरिव निवसानि उन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदिति ऊर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विद्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं
धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः गेहे वित्ते कलत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति सोऽयं वह्नेषु नो वा परमिह परतः साम्प्रतञ्चाक्षिकर्ण त्वज्जिह्वाद्या विकर्षन्ति अवशमतयितः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवान्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्त मामाक्षिप विषयरसे पाहि मां मारुतेश सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पा शरणं श्री हरये नमः।